आज रंगपंचमी असल्याने दुपारी 4:30 वाजता द्वारकामाई मंदिरामध्ये घंटानाद होईल। सायंकाळी 5 वाजता बाबांच्या रथाची गावातून मिरवणूक निघेल। गावातून मिरवणूक परत आल्यानंतर धूप आरती शुरू हुई। आज रंगपंचमी होने के कारण दोपहर 4:30 बजे द्वारकामाई मंदिर में घंटानाद होगा। शाम 5 बजे बाबा के रथ की शोभा यात्रा गांव से निकलेगी। शोभा यात्रा वापस आने के बाद धूप आरती शुरू होगी। आता शिर्डी माझे पंढरपूर ही आरती होईल। आरतीनंतर दर्शनास प्रारंभ होईल। अब शिर्डी माझे पंढरपूर यह आरती होगी। आरती के बाद दर्शन कतार शुरू होगी। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। ओम इदं विष्णुरबीजक्रमे त्रिधानिदधिपदं समूढमसि वाक्कुसूरे स्वाहा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्यो अतद्धूपः वनस्पते रसोद्भूतो गन्धाद्यो गन्धगुत्तमः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपं समर्पयामि साज्यं जवरति संयुक्तं वह्निना योजितं मया दीपं ग्रहाण देवेश त्रैलोक्योतिमिरावह। दीपं समर्पयामि धूपदीपान्तरेण उपहार नैवेद्यं निवेदयामि।